अस्य श्रीसूर्यसहस्रनाम स्तोत्रस्य वेदव्यास ऋषिः अनुष्टुप्छन्दः सविता देवता अभीष्टसिद्ध्यर्थे जपे विनियोगः। विश्वविद् विश्वजित्कर्ता विश्वात्मा विश्वतोमुख विश्वेश्वरो विश्वयोनिर्नियतात्मा जितेन्द्रियः कालाश्रयः कालकर्ता कालः कालनाशनः महायोगी महासिद्धिर् महात्मा सुमहाबलः प्रभुर्विभुर्भूतनाथो भूतात्मा भुवनेश्वरः भूतभव्यो भावितात्मा भूतान्तःकरणं शिवः शरण्यः कमलानन्दो नन्दनो नन्दवर्धनः वरेण्यो वरदो योगी सुसंयुक्तः प्रकाशकः प्राप्तयानः परप्राणः भूतात्मा प्रियतः प्रियः नयः सहस्रवात्साधुर् दिव्यकुण्डलमण्डितः अव्यङ्गधारि धीरात्मा सविता वायुवाहनः समाहितमतिर्दाता विधाता कृतमङ्गलः प्रपन्ने कल्पपातुत्रः सुमना धर्मवत्सलः समायुक्तो विमुक्तात्मा हुतात्मा कृतिनाम्बरः अविचिन्त्य वपुश्रेष्ठो महायोगी महेश्वरः कान्तः कामानिरादित्यो नियतात्मा निराकुलः सप्तसप्तिरचिन्त्यात्मा महाकारुणिकोत्तमः सञ्जीवनो जीवनाथो जयो जीवो जगत्पति अयुक्तो विश्वनिलयः संविभागे वृषध्वज वृषाकपिः कल्पकर्ता कल्पान्तकर्णो रविः